भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविज्ञानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथं। श्रीविष्णवे नमः। इति ध्यानं श्रीविष्णु सहस्रनामावली। ॐ विश्वस्मै नमः। ॐ विष्णवे नमः। ॐ वषट्काराय नमः। ॐ भूतभव्यभवप्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भवाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ भूतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमगतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविदानेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नासिवपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वाय नमः। ॐ सर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाणवे नमः। ॐ भूतादये नमः। ॐ निधिव्याय नमः। ॐ सम्भवाय नमः। ॐ भावनाय नमः। ॐ भद्रे नमः। ॐ प्रभवाय नमः। ॐ प्रभवे नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ सम्भवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महास्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुकामाय नमः। ॐ अप्रम्याय नमः। ॐ हर्षिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ सविष्ठाय नमः। ॐ सवितृध्रुवाय नमः। ॐ अग्रयाय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रसन्नाय नमः। ॐ प्रभुताय नमः। ॐ त्रिगुणधाम्ने नमः। ॐ पवित्राय नमः। ॐ मङ्गलाय परस्मै नमः। ॐ ईशानाय नमः। ॐ प्राणाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय। गणेशे नमः। ॐ प्रजाभवाय नमः। ॐ अहने नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ भद्राय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वदये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ अमेयात्मने नमः। ॐ सर्वयोगिनीसुताय नमः। ॐ वसुवे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ स्वात्मने नमः। ॐ संहिताय नमः। ॐ समाय नमः। ॐ अमुदाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ वृषकर्मणे नमः। ॐ वृषाकृतये नमः। ॐ रुद्राय नमः। ॐ बहुशीर्षे नमः। ॐ बभ्रये नमः। ॐ विश्वयोनये नमः। ॐ शुचिश्रवसे नमः। ॐ अमृताय नमः। ॐ शाश्वतस्थाण्वे नमः। ॐ वरारोहाय नमः। ॐ महातपसे नमः। ॐ सर्वगाय नमः। ॐ सर्वविद्भानवे नमः। ॐ विश्वकसेनाय नमः। ॐ जनार्दनाय नमः। ॐ वेदाय नमः। ॐ वेदविदे नमः। ॐ अव्यङ्गाय नमः। ॐ वेदाङ्गाय नमः। ॐ वेदविदे नमः। ॐ कवये नमः। ॐ लोकाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ धर्माध्यक्षाय नमः। ॐ कृताकृताय नमः। ॐ चतुरात्मने नमः। ॐ चतुर्भुजाय नमः। ॐ चतुर्दशाय नमः। ॐ चतुर्भुजाय नमः। ॐ भाजिस्रवे नमः। ॐ भोजनाय नमः। ॐ भोगत्रे नमः। ॐ वैष्णवे नमः। ॐ जगदादिजाय नमः। ॐ अन्धाय नमः। ॐ विजयाय नमः। ॐ नेत्रे नमः। ॐ विश्वयोनये नमः। ॐ पुनर्वसुवे नमः। ॐ उपेन्द्राय नमः। ॐ वामनाय नमः। ॐ वासवे नमः। ॐ अमोघाय नमः। ॐ सुचे नमः। ॐ उदिताय नमः। ॐ अत्रिकाय नमः। ॐ संग्रहाय नमः। ॐ सर्गाय नमः। ॐ धृतात्मने नमः। ॐ नियमाय नमः। ॐ यमाय नमः। ॐ वेदाय नमः। ॐ वैधाय नमः। ॐ सदायोगिने नमः। ॐ विरग्ने नमः। ॐ माधवाय नमः। ॐ मधवे नमः। ॐ अत्रिज्ञाय नमः। ॐ महामायाय नमः। ॐ महोत्साहाय नमः। ॐ महाबलाय नमः। ॐ महाबुद्धये नमः। ॐ महावीर्याय नमः। ॐ महाशक्तये नमः। ॐ महादुतये नमः। ॐ अनिमेषवपुषे नमः। ॐ श्रीमते नमः। ॐ अमेयात्मने नमः। ॐ महादीर्घे नमः। ॐ महेश्वराय नमः। ॐ महिभद्रे नमः। ॐ श्रीनिवासाय नमः। ॐ सदाशये नमः। ॐ अनिरुद्धाय नमः। ॐ सुरानन्दाय नमः। ॐ गोविन्दाय नमः। ॐ गोविन्दपतये नमः। ॐ मरीचे नमः। ॐ गमनाय नमः। ॐ हंसाय नमः। ॐ सुवर्णाय नमः। ॐ भुजगोत्तमाय नमः। ॐ हिरण्यनाभाय नमः। ॐ सुतपसे नमः। ॐ पद्मनाभाय नमः। ॐ प्रजापतये नमः। ॐ अमृतवे नमः। ॐ सर्वदशे नमः। ॐ सिंहाय नमः। ॐ सर्वारे नमः। ॐ सन्धिमते नमः। ॐ स्थिराय नमः। ॐ अजाय नमः। ॐ दुर्मसाय नमः। ॐ शास्त्रे नमः। ॐ विश्वकात्मने नमः। ॐ सुरहरिते नमः। ॐ गुरुवे नमः। ॐ गुरुतमाय नमः। ॐ धाम्ने नमः। ॐ सत्याय नमः। ॐ सत्यपराक्रमाय नमः। ॐ ॐ निमिषाय नमः। ॐ अनिमिषाय नमः। ॐ श्रवणे नमः। ॐ वाचस्पते नमः। ॐ अग्रणे नमः। ॐ ब्राह्मणे नमः। ॐ श्रीमते नमः। ॐ न्यायाय नमः। ॐ नेत्रे नमः। ॐ समीरणाय नमः। ॐ सहस्रमुखे नमः। ॐ विश्वात्मने नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रबले नमः। ॐ अवतरणाय नमः। ॐ निवृत्तात्मने नमः। ॐ समृताय नमः। ॐ संपदनाय नमः। ॐ अहसवताय नमः। ॐ वह्निवे नमः। ॐ अनिलाय नमः। ॐ धरणिधराय नमः। ॐ सुप्रसादाय नमः। ॐ प्रसन्नात्मने नमः। ॐ विश्वभुजे नमः। ॐ विश्वदुगे नमः। ॐ विभवे नमः। ॐ सत्कर्त्रे नमः। ॐ सत्कृताय नमः। ॐ साधवे नमः। ॐ जाह्नवे नमः। ॐ नारायणाय नमः। ॐ नाराय नमः। ॐ असंख्याय नमः। ॐ अप्रमेयात्मने नमः। ॐ विशिष्टाय नमः। ॐ शिष्टगुणे नमः। ॐ शुचे नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसंकल्पाय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धिसाधनाय नमः। ॐ वृक्षायिने नमः। ॐ वृषभाय नमः। ॐ विष्णवे नमः। ॐ वृषभर्णवे नमः। ॐ वृषधराय नमः। ॐ वर्धनाय नमः। ॐ वर्धमानाय नमः। ॐ विनीताय नमः। ॐ श्रुतिसागराय नमः। ॐ सुभुजाय नमः। ॐ दुर्धराय नमः। ॐ वाग्मिने नमः। ॐ महेन्द्राय नमः। ॐ वसुदाय नमः। ॐ वसुवे नमः। ॐ नेकरूपाय नमः। ॐ बहुरूपाय नमः। ॐ शिपिविष्टाय नमः। ॐ प्रकाशनाय नमः। ॐ अजस्वज्योतिधराय नमः। ॐ प्रकाशात्मने नमः। ॐ प्रतापनाय नमः। ॐ रुद्राय नमः। ॐ स्पष्टनाथाय नमः। ॐ मन्त्राय नमः। ॐ चन्द्रासुरे नमः। ॐ भास्करद्युतये नमः। ॐ अमृतासुरभवाय नमः। ॐ भानवे नमः। ॐ शशिबिन्दवे नमः। ॐ सुरेश्वराय नमः। ॐ औषधाय नमः। ॐ जगत्सत्वे नमः। ॐ सत्यधर्मपराक्रमाय नमः। ॐ भूतभव्यनाथाय नमः। ॐ पवनाय नमः। ॐ पावनाय नमः। ॐ अनलाय नमः। ॐ कामदने नमः। ॐ कामकृते नमः। ॐ कान्ताय नमः। ॐ कामाय नमः। ॐ कामप्रदाय नमः। ॐ प्रभवे नमः। ॐ योगाधिकृते नमः। ॐ युगावताय नमः। ॐ एकमायाय नमः। ॐ महासनाय नमः। ॐ अदृश्याय नमः। ॐ अव्यक्तरूपाय नमः। ॐ सहस्रगीते नमः। ॐ अनन्तगीते नमः। ॐ इष्टाय नमः। ॐ इष्टाय नमः। ॐ श्रीश्रेष्ठाय नमः। ॐ श्रीखण्डिने नमः। ॐ नहुषाय नमः। ॐ वृषाय नमः। ॐ क्रोधग्ने नमः। ॐ क्रोधक्रोधग्ने नमः। ॐ विश्वभावे नमः। ॐ महिधराय नमः। ॐ अच्युताय नमः। ॐ प्रथिताय नमः। ॐ प्राणाय नमः। ॐ प्राणदाय नमः। ॐ भास्वानुजाय नमः। ॐ अपानिधये नमः। ॐ अधिष्ठानाय नमः। ॐ अप्रमेयाय नमः। ॐ प्रतिष्ठाय नमः। ॐ स्कन्दाय नमः। ॐ स्कन्दराय नमः। ॐ दुर्याय नमः। ॐ वरदाय नमः। ॐ वायुवाहनाय नमः। ॐ वासुदेवाय नमः। ॐ पुरजभानवे नमः। ॐ आदिदेवाय नमः। ॐ पुरन्दराय नमः। ॐ अशोकाय नमः। ॐ तारणाय नमः। ॐ ताराय नमः। ॐ सूराय नमः। ॐ शौर्ये नमः। ॐ जनेश्वराय नमः। ॐ अनुकूलाय नमः। ॐ सात्वताय नमः। ॐ पद्मिने नमः। ॐ पद्मनिवेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अरविन्दाक्षाय नमः। ॐ पद्मगर्भाय नमः। ॐ शरीरभूते नमः। ॐ महादेवे नमः। ॐ रुद्राय नमः। ॐ भूतात्मने नमः। ॐ महाक्षाय नमः। ॐ गरुडध्वजाय नमः। ॐ अतुलाय नमः। ॐ सर्वाय नमः। ॐ भीमाय नमः। ॐ समयज्ञाय नमः। ॐ हरिहर्ये नमः। ॐ सर्वलक्षणलक्षणाय नमः। ॐ लक्ष्मीवते नमः। ॐ समितिजयाय नमः। ॐ विश्राय नमः। ॐ रोहिताय नमः। ॐ मार्गहेतवे नमः। ॐ दामोदराय नमः। ॐ सहाय नमः। ॐ महिधराय नमः। ॐ महाभागाय नमः। ॐ वेदवते नमः। ॐ अमितसनाय नमः। ॐ उद्भवाय नमः। ॐ सुवर्णाय नमः। ॐ देवाय नमः। ॐ श्रीगर्भाय नमः। ॐ परमेश्वराय नमः। ॐ करणाय नमः। ॐ कारणाय नमः। ॐ कर्त्रे नमः। ॐ विकर्त्रे नमः। ॐ गहनाय नमः। ॐ योगाय नमः। ॐ व्यवसायाय नमः। ॐ व्यवस्थानाय नमः। ॐ संस्थानाय नमः। ॐ स्थानाय नमः। ॐ ध्रुवाय नमः। ॐ परमये नमः। ॐ परमाय नमः। ॐ स्पष्टाय नमः। ॐ तुष्टाय नमः। ॐ पुष्टाय नमः। ॐ सुभीषणाय नमः। ॐ रामाय नमः। ॐ विरामाय नमः। ॐ वीर्याय नमः। ॐ मायाय नमः। ॐ नेयाय नमः। ॐ नयाय नमः। ॐ अन्याय नमः। ॐ वीराय नमः। ॐ शक्तिमदाश्रेष्ठाय नमः। ॐ धर्माय नमः। ॐ धर्मविरुद्धमाय नमः। ॐ वैकुण्ठाय नमः। ॐ पुरुषाय नमः। ॐ प्राणाय नमः। ॐ प्राणाय नमः। ॐ प्रणवाय नमः। ॐ पृथ्वे नमः। ॐ हिरण्यगर्भाय नमः। ॐ शत्रुघ्नाय नमः। ॐ व्याप्ताय नमः। ॐ वायवे नमः। ॐ अदृश्याय नमः। ॐ ऋतवे नमः। ॐ सुदर्शनाय नमः। ॐ कालाय नमः। ॐ परमेष्ठिने नमः। ॐ परिग्रहाय नमः। ॐ उग्राय नमः। ॐ संवत्सराय नमः। ॐ दक्षाय नमः। ॐ विश्रमाय नमः। ॐ विश्वदर्शनाय नमः। ॐ विस्तराय नमः। ॐ सावधाने नमः। ॐ प्रमाणाय नमः। ॐ विजयव्याय नमः। ॐ अर्थाय नमः। ॐ अनर्थाय नमः। ॐ महाघोषाय नमः। ॐ महाभोगाय नमः। ॐ महाधनाय नमः। ॐ अनिर्णयाय नमः। ॐ सर्विष्ठाय नमः। ॐ अभुवे नमः। ॐ धर्मरूपाय नमः। ॐ महामखाय नमः। ॐ नक्षत्रिणे नमः। ॐ नक्षत्रिणे नमः। ॐ समाय नमः। ॐ सामाय नमः। ॐ सविनयाय नमः। ॐ यज्ञाय नमः। ॐ विजयाय नमः। ॐ हरिजाय नमः। ॐ क्रतवे नमः। ॐ सत्राय नमः। ॐ सदागतये नमः। ॐ सर्वदर्शिने नमः। ॐ विमुखात्मने नमः। ॐ सर्वज्ञाय नमः। ॐ ज्ञानमुक्ताय नमः। ॐ सुव्रताय नमः। ॐ सुमुखाय नमः। ॐ सूक्ष्माय नमः। ॐ सुरसाय नमः। ॐ सुखदाय नमः। ॐ सुदेहे नमः। ॐ मनोहराय नमः। ॐ चित्तक्रोधाय नमः। ॐ वीरबाहवे नमः। ॐ विदारणाय नमः। ॐ स्वप्नाय नमः। ॐ सहस्राय नमः। ॐ व्यापिने नमः। ॐ नेकात्मने नमः। ॐ नेकर्मकृते नमः। ॐ वत्सराय नमः। ॐ वत्सलाय नमः। ॐ वत्सिने नमः। ॐ रत्नगर्भाय नमः। ॐ धनेश्वराय नमः। ॐ धर्मरूपे नमः। ॐ धर्मकृते नमः। ॐ धर्मणे नमः। ॐ सते नमः। ॐ असते नमः। ॐ क्षराय नमः। ॐ अक्षराय नमः। ॐ अविज्ञात्रे नमः। ॐ सहस्रात्रे नमः। ॐ विधात्रे नमः। ॐ कृतलक्षणाय नमः। ॐ गर्भस्थिने नमः। ॐ सर्वसाय नमः। ॐ शिवाय नमः। ॐ भूतमहेश्वराय नमः। ॐ आदिदेवाय नमः। ॐ महादेवाय नमः। ॐ देवेशाय नमः। ॐ देवगुरुवे नमः। ॐ उत्तराय नमः। ॐ गौपये नमः। ॐ गोपत्रे नमः। ॐ ज्ञानगम्याय नमः। ॐ पुरातनाय नमः। ॐ सलिलभूतभूते नमः। ॐ भोगत्रे नमः। ॐ कवीन्द्राय नमः। ॐ भूरिदक्षिणाय नमः। ॐ सौम्पाय नमः। ॐ अमृताय नमः। ॐ सोमाय नमः। ॐ पुरुजिते नमः। ॐ पुरुषोत्तमाय नमः। ॐ वीर्याय नमः। ॐ जयाय नमः। ॐ सत्यसंगाय नमः। ॐ दसहाय नमः। ॐ शाश्वतपतये नमः। ॐ जीवाय नमः। ॐ विनीतस्मये नमः। ॐ मुकुन्दाय नमः। ॐ अमित्रिक्रमाय नमः। ॐ अबोधिनिये नमः। ॐ अनन्तात्मने नमः। ॐ मोहनिशयाय नमः। ॐ अंतकाय नमः। ॐ अजाय नमः। ॐ महादाय नमः। ॐ स्वभाव्याय नमः। ॐ चितामित्राय नमः। ॐ प्रमोदनाय नमः। ॐ आनन्दाय नमः। ॐ नन्ददाय नमः। ॐ नन्दाय नमः। ॐ सत्यधर्मणे नमः। ॐ त्रिविक्रमाय नमः। ॐ महर्षि कपिलाचार्याय नमः। ॐ कृतघ्नाय नमः। ॐ मेदिनीपते नमः। ॐ त्रिपदाय नमः। ॐ त्रिसाध्याय नमः। ॐ महासुराय नमः। ॐ कृताकृते नमः। ॐ महावराय नमः। ॐ गोविन्दाय नमः। ॐ सुमित्राय नमः। ॐ कनकागदिने नमः। ॐ गुह्याय नमः। ॐ गभीराय नमः। ॐ गहनाय नमः। ॐ गुप्ताय नमः। ॐ चक्रगदाधराय नमः। ॐ वेश्वे नमः। ॐ स्वाङ्गाय नमः। ॐ अजिताय नमः। ॐ कृष्णाय नमः। ॐ दधाय नमः। ॐ संकर्षणाय नमः। ॐ अच्युताय नमः। ॐ वरुणाय नमः। ॐ वारुणाय नमः। ॐ वृक्षाय नमः। ॐ पुष्कराक्षाय नमः। ॐ महामनसे नमः। ॐ भगवते नमः। ॐ भगवते नमः। ॐ आनंदिने नमः। ॐ वनमालिने नमः। ॐ हलायुधाय नमः। ॐ आदित्याय नमः। ॐ ज्योतिरादित्याय नमः। ॐ सहिष्णवे नमः। ॐ गतिसत्मयाय नमः। ॐ सुगर्वे नमः। ॐ खण्डपरशुवे नमः। ॐ दारुणाय नमः। ॐ द्रव्यमुखाय नमः। ॐ दिवस्पुषे नमः। ॐ सर्वव्यर्थाय नमः। ॐ वाचस्पतिये नमः। ॐ अयोनिजाय नमः। ॐ त्रिसाम्ने नमः। ॐ साङ्गाय नमः। ॐ सामाय नमः। ॐ निर्वाणाय नमः। ॐ व्यस्ताय नमः। ॐ विष्णवे नमः। ॐ संन्यासृते नमः। ॐ समाय नमः। ॐ शान्ताय नमः। ॐ निष्ठशान्तिपरायणाय नमः। ॐ सुभगाय नमः। ॐ शान्तिदाताय नमः। ॐ सदस्ये नमः। ॐ कुमुदाय नमः। ॐ कौलेशाय नमः। ॐ गोहिताय नमः। ॐ गोपतये नमः। ॐ गोपत्रे नमः। ॐ वृषभाय नमः। ॐ वृषप्रियाय नमः। ॐ अनिवर्तिने नमः। ॐ निवृतात्मने नमः। ॐ संक्षेत्रे नमः। ॐ क्षेमकृते नमः। ॐ शिवाय नमः। ॐ श्रीवत्सवत्से नमः। ॐ श्रीवासाय नमः। ॐ श्रीपतये नमः। ॐ श्रीमन्तावराय नमः। ॐ श्रीराय नमः। ॐ श्रीसाय नमः। ॐ श्रीनिवासाय नमः। ॐ श्रीनिधये नमः। ॐ श्रीविभवाय नमः। ॐ श्रीधराय नमः। ॐ श्रीकराय नमः। ॐ श्रेयसे नमः। ॐ श्रीमते नमः। ॐ लोकाधयाय नमः। ॐ स्वच्छाय नमः। ॐ स्वाङ्गाय नमः। ॐ सदानन्दाय नमः। ॐ नन्दिने नमः। ॐ ज्योतिगणेश्वराय नमः। ॐ विजयात्मने नमः। ॐ विजयात्मने नमः। ॐ सद्विद्ये नमः। ॐ सिद्धिसंसाय नमः। ॐ उदीर्णाय नमः। ॐ सर्वस्वसुरे नमः। ॐ अनिशाय नमः। ॐ शाश्वत्याय नमः। ॐ भूष्याय नमः। ॐ भूषणाय नमः। ॐ भूतये नमः। ॐ विश्वकाय नमः। ॐ शोकनाशाय नमः। ॐ अजिस्मिने नमः। ॐ अजिताय नमः। ॐ कुम्भाय नमः। ॐ विशुद्धात्मने नमः। ॐ विशोधनाय नमः। ॐ अनिरुद्धाय नमः। ॐ अप्रतिनध्याय नमः। ॐ प्रद्युम्नाय नमः। ॐ अमितविक्रमाय नमः। ॐ कालीविघ्ने नमः। ॐ वीराय नमः। ॐ शौर्ये नमः। ॐ सुरेन्द्राय नमः। ॐ तिलोकात्मने नमः। ॐ तिलोकेशाय नमः। ॐ केशवाय नमः। ॐ केशिने नमः। ॐ हर्ये नमः। ॐ कामदेवाय नमः। ॐ कामबालाय नमः। ॐ कामिने नमः। ॐ कान्ताय नमः। ॐ क्रोधागमाय नमः। ॐ अनिकेशभुक्ते नमः। ॐ विष्णवे नमः। ॐ वीराय नमः। ॐ अनन्ताय नमः। ॐ धनञ्जयाय नमः। ॐ ब्रह्मणाय नमः। ॐ ब्रह्मभूते नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मणे नमः। ॐ ब्रह्मविवर्धनाय नमः। ॐ ब्रह्मविदे नमः। ॐ ब्राह्मणाय नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मणाय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ महाक्रमाय नमः। ॐ महाकर्मणे नमः। ॐ महातेजसे नमः। ॐ महोर्गाय नमः। ॐ महाक्रतवे नमः। ॐ महायज्ञे नमः। ॐ महायज्ञाय नमः। ॐ महाहविषे नमः। ॐ सविताय नमः। ॐ स्तौप्रियाय नमः। ॐ स्तोत्राय नमः। ॐ सुद्वे नमः। ॐ स्तोत्रे नमः। ॐ रणप्रियाय नमः। ॐ पूर्णाय नमः। ॐ पूर्णचित्रे नमः। ॐ पुण्याय नमः। ॐ पुण्यकीर्तये नमः। ॐ अनम्याय नमः। ॐ मनोजवाय नमः। ॐ तीर्थकराय नमः। ॐ वसुरेक्षे नमः। ॐ वसुप्रदाय नमः। ॐ सुवर्णवर्णाय नमः। ॐ वासुदेवाय नमः। ॐ वसुवे नमः। ॐ वसुवंशे नमः। ॐ हविषे नमः। ॐ सद्गतये नमः। ॐ सत्कृतये नमः। ॐ सताय नमः। ॐ सद्भूताय नमः। ॐ सत्परायणाय नमः। ॐ सुरसेनाय नमः। ॐ यदुशेषाय नमः। ॐ शक्तिवासाय नमः। ॐ सुयामुनाय नमः। ॐ भूतावासाय नमः। ॐ वासुदेवाय नमः। ॐ सर्वशून्याय नमः। ॐ अनलाय नमः। ॐ दर्पणे नमः। ॐ दर्पदाय नमः। ॐ दग्धाय नमः। ॐ रुद्राय नमः। ॐ अपराज्याय नमः। ॐ विश्वमूर्तये नमः। ॐ महामूर्तये नमः। ॐ दीप्तमूर्तये नमः। ॐ अमूर्तिमते नमः। ॐ अनेकमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ सद्मूर्तये नमः। ॐ सदाननाय नमः। ॐ एकाय नमः। ॐ नेकाय नमः। ॐ सवाय नमः। ॐ काय नमः। ॐ कस्मै नमः। ॐ यस्मै नमः। ॐ तस्मै नमः। ॐ पद्मोद्गमाय नमः। ॐ लोकबन्धवे नमः। ॐ लोकनाथाय नमः। ॐ माधवाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सुवर्णवर्णाय नमः। ॐ हेमंगाय नमः। ॐ वरंगाय नमः। ॐ चन्द्राग्निने नमः। ॐ विरग्ने नमः। ॐ विष्णुवाय नमः। ॐ सूर्याय नमः। ॐ रुद्रशिषे नमः। ॐ अचलाय नमः। ॐ चलाय नमः। ॐ अमानिने नमः। ॐ मान्दाय नमः। ॐ मान्याय नमः। ॐ लोकस्वामिने नमः। ॐ तिलोद्योगे नमः। ॐ सुमेधसे नमः। ॐ मेघाय नमः। ॐ धन्याय नमः। ॐ सत्यमेक्षे नमः। ॐ धराधराय नमः। ॐ तेजोपुरुषाय नमः। ॐ दुर्निधराय नमः। ॐ सर्वशस्त्रभूताय नमः। ॐ प्रग्रहाय नमः। ॐ निग्रहाय नमः। ॐ व्यग्रहाय नमः। ॐ नेत्सुखाय नमः। ॐ गदाध्वजाय नमः। ॐ चतुर्मूर्तये नमः। ॐ चतुर्भागे नमः। ॐ चतुर्विहाय नमः। ॐ चतुर्गजे नमः। ॐ चतुरात्मने नमः। ॐ चतुर्भवाय नमः। ॐ चतुर्वेदविदे नमः। ॐ एकपदे नमः। ॐ समावताय नमः। ॐ निवृत्तात्मने नमः। ॐ दुर्जयाय नमः। ॐ दुष्निक्रमाय नमः। ॐ दुर्लभाय नमः। ॐ दुर्गमाय नमः। ॐ दुर्गाय नमः। ॐ दुरावासाय नमः। ॐ दुरारिघ्ने नमः। ॐ सुभङ्गाय नमः। ॐ लोकसारंगाय नमः। ॐ सुनन्द्रे नमः। ॐ तन्तुवर्धनाय नमः। ॐ इन्द्रकर्मणे नमः। ॐ महाकर्मणे नमः। ॐ कृतकर्मणे नमः। ॐ कृतागमाय नमः। ॐ उद्भवाय नमः। ॐ सुन्दराय नमः। ॐ सुन्दाय नमः। ॐ रत्नाभाय नमः। ॐ सुलोचनाय नमः। ॐ अरुणाय नमः। ॐ वाजसनाय नमः। ॐ शृङ्गिणे नमः। ॐ जयन्ताय नमः। ॐ सर्वविधिने नमः। ॐ सुवर्णबिन्दवे नमः। ॐ अक्षोभ्याय नमः। ॐ सर्वलोकेश्वराय नमः। ॐ महारथाय नमः। ॐ महागताय नमः। ॐ महाभूताय नमः। ॐ महानिधिये नमः। ॐ कुमुदाय नमः। ॐ कुन्द्राय नमः। ॐ कुन्दाय नमः। ॐ पर्जन्याय नमः। ॐ पवनाय नमः। ॐ अनिलाय नमः। ॐ अमृताय नमः। ॐ अमृतभूषे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वतोमुखाय नमः। ॐ सुलभाय नमः। ॐ सुरताय नमः। ॐ सिद्धाय नमः। ॐ शत्रुजिते नमः। ॐ शत्रुघ्नाय नमः। ॐ नयपुराय नमः। ॐ अधुकराय नमः। ॐ अश्वत्थाय नमः। ॐ चारुरत्नशिखराय नमः। ॐ सहस्रजिषे नमः। ॐ सप्तजीवाय नमः। ॐ सप्तदशे नमः। ॐ सप्तवर्णाय नमः। ॐ अमृते नमः। ॐ अनघाय नमः। ॐ अजित्याय नमः। ॐ भयभूते नमः। ॐ भयनाशनाय नमः। ॐ अनवे नमः। ॐ भुवते नमः। ॐ क्रूसाय नमः। ॐ स्थूलाय नमः। ॐ गुणभूते नमः। ॐ निर्गुणाय नमः। ॐ महते नमः। ॐ अद्भुताय नमः। ॐ स्वदुताय नमः। ॐ स्वस्याय नमः। ॐ प्रातुस्ताय नमः। ॐ वत्सवर्णाय नमः। ॐ बालभूते नमः। ॐ अतीताय नमः। ॐ योगिने नमः। ॐ योगिसाय नमः। ॐ सर्वकामदाय नमः। ॐ आश्रमाय नमः। ॐ समणाय नमः। ॐ सामाय नमः। ॐ सुपर्णाय नमः। ॐ वायुवाहनाय नमः। ॐ नरुधराय नमः। ॐ धनुर्वेदाय नमः। ॐ दण्डाय नमः। ॐ दंशित्रे नमः। ॐ दमाय नमः। ॐ अप्रतिज्ञाय नमः। ॐ सर्वसहाय नमः। ॐ नियन्त्रे नमः। ॐ नियमाय नमः। ॐ यमाय नमः। ॐ सत्वते नमः। ॐ सात्विकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ अभिप्रियाय नमः। ॐ प्रियाय नमः। ॐ अहाय नमः। ॐ प्रियकृते नमः। ॐ प्रियवर्धनाय नमः। ॐ विहाय सर्वज्ञे नमः। ॐ ज्योतिषे नमः। ॐ सूर्ये नमः। ॐ हुतभुजे नमः। ॐ विभवे नमः। ॐ रविये नमः। ॐ विरोचनाय नमः। ॐ सूर्याय नमः। ॐ सवित्रे नमः। ॐ रविलोचनाय नमः। ॐ अनन्ताय नमः। ॐ हुतभुजे नमः। ॐ भगवत्रे नमः। ॐ सुखदाय नमः। ॐ निर्जाय नमः। ॐ अग्रजाय नमः। ॐ निर्व्याय नमः। ॐ सदाशिवे नमः। ॐ लोकाधिष्ठाय नमः। ॐ अद्भुताय नमः। ॐ सनातने नमः। ॐ सनातनाय नमः। ॐ कपिलाय नमः। ॐ कपिले नमः। ॐ अव्याय नमः। ॐ स्वस्तिकाय नमः। ॐ स्वस्तिकृते नमः। ॐ स्वस्तिने नमः। ॐ स्वस्तिभुजे नमः। ॐ स्वस्तिदक्षिणाय नमः। ॐ अरुद्राय नमः। ॐ कुण्डलिने नमः। ॐ चक्रणे नमः। ॐ विक्रमणे नमः। ॐ उदितशासनाय नमः। ॐ शब्दादिगाय नमः। ॐ शब्दसहाय नमः। ॐ शिशिराय नमः। ॐ सर्वनिकराय नमः। ॐ अक्रूराय नमः। ॐ पेशवाय नमः। ॐ दक्षाय नमः। ॐ दक्षिणाय नमः। ॐ सविनवराय नमः। ॐ विदुतमाय नमः। ॐ विदभवाय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ उत्तरणाय नमः। ॐ दुष्कृतिने नमः। ॐ पुण्याय नमः। ॐ दुःस्वप्नाय नमः। ॐ विरदे नमः। ॐ रक्षणाय नमः। ॐ सन्ताय नमः। ॐ जीवनाय नमः। ॐ परिविष्टाय नमः। ॐ अनन्तरूपाय नमः। ॐ अनन्त्रिये नमः। ॐ चिन्मन्वे नमः। ॐ भयाभयाय नमः। ॐ ॐ चतुरस्राय नमः। ॐ गव्यात्मने नमः। ॐ विदिशाय नमः। ॐ व्यादिशाय नमः। ॐ दिशाय नमः। ॐ अन्नदये नमः। ॐ भुवे नमः। ॐ भुवलक्ष्म्ये नमः। ॐ सूर्याय नमः। ॐ रुचिरङ्गाय नमः। ॐ जननाय नमः। ॐ जन्मनाय नमः। ॐ भीमाय नमः। ॐ भीमपराक्रमाय नमः। ॐ आदरणीयाय नमः। ॐ धात्रे नमः। ॐ पुष्पहासाय नमः। ॐ प्रजागराय नमः। ॐ उद्गराय नमः। ॐ सप्तजराय नमः। ॐ प्राणाय नमः। ॐ पर्वाय नमः। ॐ प्राणाय नमः। ॐ ब्रह्मणाय नमः। ॐ प्राणनिलयाय नमः। ॐ प्राणभूते नमः। ॐ प्राणजीवनाय नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वविदे नमः। ॐ जगद्गुणे नमः। ॐ जन्ममृत्युजरानिलाय नमः। ॐ भूर्भुवस्सुवे नमः। ॐ ताराय नमः। ॐ सवित्रे नमः। ॐ प्रतिपदाय नमः। ॐ यज्ञाय नमः। ॐ यज्ञपतये नमः। ॐ यज्वने नमः। ॐ यज्ञदाय नमः। ॐ यज्ञवाहनाय नमः। ॐ यज्ञभूते नमः। ॐ यज्ञकृते नमः। ॐ यज्ञिने नमः। ॐ यज्ञभुजे नमः। ॐ यज्ञसाधनाय नमः। ॐ यज्ञभूते नमः। ॐ यज्ञगुह्याय नमः। ॐ अन्नाय नमः। ॐ अन्नदाय नमः। ॐ आत्मनिये नमः। ॐ स्वयंजाताय नमः। ॐ वैखर्णाय नमः। ॐ सान्त्वनाय नमः। ॐ दीर्घिनन्दाय नमः। ॐ सरस्वे नमः। ॐ श्रीसाय नमः। ॐ पापनाशाय नमः। ॐ शङ्खपुत्रे नमः। ॐ नन्दगिने नमः। ॐ चक्रणीये नमः। ॐ सार्धवने नमः। ॐ गदाधराय नमः। ॐ रथापाण्ये नमः। ॐ अक्षोभ्याय नमः। ॐ सर्वप्राणायुधाय नमः। ॐ नमो भगवते वासुदेवाय। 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 ॐ नमः शिवाय। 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 बोलो हरि हर भगवान की जय। बोलो लक्ष्मी नारायण भगवान की जय। बोलो विष्णु नारायण भगवान की जय। बोलो बद्री नारायण भगवान की जय। बोलो कृष्ण कन्हैया लाल की जय। श्री राम चंद्र भगवान की जय। पवन सुत हनुमान की जय। सद्गुरु साईनाथ महाराज की जय। बोलो गजानन महाराज की जय। बोलो जलाराम बापानी जय। बोलो वीरबाई मात की जय। बोलो बजरंगदास बापानी जय। बोलो श्री आदि शक्ति अम्बे मात की जय। बोलो भवानी मात की जय। बोलो नमः पार्वती पते हर हर महादेव। इति श्री विष्णु दिव्य सहस्रनामावली संपूर्ण।